शारदा शारदाम्बुज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात् पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् श्री गुरुभ्यो नमः। भूमागणस्य पक्षतः संस्कृत भारती सहयोगेन आयोजितानां पञ्च संस्कृत सम्भाषण वर्गाणां समापन समारोहे वयं सर्वे समवेताः स्मः। अहं सर्वेभ्यः नमस्कारं विधाय कार्यक्रमस्य निर्विघ्न परिसमाप्तये मंगलाचरणं कर्तुं कुमारी गगना भगिनी प्रार्थयामि। शिवशक्त्या देवो मुखसु कुशल स्पन्दितुमपि अतः स्वामाराध्यां हरिहर विरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृत पुण्यः प्रभवति तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकान् विकलम् वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरस्सं शुभ्यैनं भजति भसितो धूलन विधिं। धन्यवादाः। सुमधुरध्वनिना मङ्गलम् आचरितवत्यै गगना भगिनी धन्यवादाः। अधुना अतिथीनां स्वागतपुरस्सरं प्रास्ताविकं वक्तुं आयोजित गणस्य डॉक्टर विश्वनाथ हेगडे महोदय प्रार्थयामि। सर्वेभ्यः नमस्कारः। या दुग्धापि न दुग्धेव कविदोग्ध्रिभिरन्वहं हृदिनः सन्निधत्तां सा सूक्तिधेनुः सरस्वती श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। अगस्ट् मासस्य त्रिंशत्तमदिनाङ्कतः आरभ्य अद्यावधि भूमापक्षतः संस्कृतभारतीसहयोगेन प्रवृत्तानां पञ्च आन्लैन् संस्कृतसम्भाषणवर्गाणां समापनसमारोहे समवेतानां समवेतेभ्यः सर्वेभ्यः अहं स्वागतवचनं व्याहरामि, नमस्कारं च विधास्यामि। अस्मिन् समापनसमारोहे अस्माभिः सम्प्रार्थितस्सन् अत्र समुपस्थितः वर्तते, मुख्यातिथिरूपेण समुपस्थितः वर्तते संस्कृतभारत्याः अखिलभारतशिक्षणप्रमुखः डाक्टर् एच् आर् विश्वास् महोदयः। एच् आर् विश्वास् महोदयस्य परिचयः इति वस्तुतः नापेक्षते, यतः सर्वे तेन परिचिताः एव। सम्पूर्णे विश्वे तस्य परिचयः संस्कृतेन सह वर्तते। आबहोः कालात् संस्कृतस्य प्रचाराय संस्कृतं यथा जनभाषा भवेत् तस्मिन् अभियाने सः आत्मानं व्यापारयन् वर्तते इत्यतः समग्रे प्रपञ्चे सः अत्यन्तं विश्रुतः अस्ति। स्व अध्यापनशैल्या स्वव्यवहारशैल्या च सः अत्यन्तं प्रीतिपात्रः वर्तते जनानां। तेन महोदयेन नैके ग्रन्थाः प्रकाशिताः सन्ति, तत्र विशिष्य मार्जालस्य मुखं दृष्टम् इति ग्रन्थाय केन्द्रीयसाहित्य अकाडमीद्वारा बालसाहित्यपुरस्कारः तेन महोदयेन लब्धः वर्तते। एवमेव सः महोदयः अनुवादकार्ये अपि अनुवादग्रन्थानपि सः लिखितवान् अस्ति, बहून् अनुवादग्रन्थान् लिखितवान्। तत्र विशिष्य कन्नडभाषायाम् आवरणम् इति डाक्टर् एस् एल् भैरप्प विश्वतः लेखकः अस्ति, तस्य ग्रन्थं सः संस्कृते अनूदितवान्। तस्य साहित्य अकाडेमी पुरस्कारः अपि प्राप्तः वर्तते। सः रघुवंशं, गङ्गालहरी इत्यादीनां ग्रन्थानां यत् पाठनं कृतवान् तदत्यन्तं प्रसिद्धञ्च वर्तते।
राष्ट्रीय संस्कृत संस्थानेन यदा वीडियो माध्यमेन यदा संस्कृत संभाषण वर्गस्य तत्र चित्रीकरणं कृतं अथवा तस्य रेकॉर्डिंग कृतं तत्रापि विश्वास महोदयः वर्तते तद् समग्रे प्रपंचे कोट्यधिक जनाः तत् दृष्टवन्तः तेन उपकृताः सन्ति। संस्कृते सह संस्कृत भाषायां अपश्चिमः पश्चिमे कौशलबोधिनी नातिचरामि इत्यादि ग्रंथान् सह अलिखत् किंच कन्नड भाषायामपि तेन नैके ग्रंथाः प्रकाशिताः सन्ति। मत्यहत्तितु हिब्रू हणपे अत्यन्तं प्रसिद्धः पिडिदु संस्कृत सूत्रव संघं शरणं गच्छामि इत्यादि नैके ग्रंथाः तेन महोदयेन प्रकाशिताः सन्ति। वस्तुतः तस्य वर्गस्य विषयेपि तस्य सहकारः अत्यन्तं वर्तते। आदौ यदा इदं चिन्तनं मम मनसि आगतं यत् अस्माभिः एवं रूपेण आन्लैन् द्वारा वर्गः सञ्चालनीयः इति तदानीं प्रथमम् अहं डाक्टर् विश्वास महोदयमेव सम्पर्कितवान्। तदानीं यत्किञ्चित् साहाय्यम् अपेक्षते तत् वयं दद्मः इति यदा तेन विश्वासः दत्तः तदानीमेव अस्माकम् इदं कार्यम् आरब्धम् इत्यतः तस्मै महोदयाय भूमापक्षतः आयोजनसमितिपक्षतश्च वयं हार्दं स्वागतम् अत्र व्याहरामः। अत्र इतोपि शिक्षकाः सन्ति, आयोजनसमितिसदस्याः सन्ति, स्वयंसेवकाः सन्ति, शतशः प्रतिभागिनः सन्ति। अहं शिबिरस्य अथवा वर्गस्य इतिवृत्तपुरस्सरम् इतिवृत्तकथनपुरस्सरम् अहं तेषां परिचयपुरस्सरञ्च अहं तेभ्यः अपि स्वागतं व्याहर्तुम् इच्छामि। ततः प्राक् अत्र नूतनप्रतिभागिनः सन्ति, बहवः पृच्छन्तः आसन् भूमा इति किमस्ति एतत् इति। एतावत्पर्यन्तमपि तेषां कृते परिचयः मया न कारितः वर्तते, अतः किञ्चित् वाक्यद्वयं तस्य विषयेपि अहं वक्तुमिच्छामि। भूमा इति शब्दस्य अर्थः भवति निरतिशयं महत् इति। तत् उपनिषति परब्रह्मणः वाचकत्वेन उच्यते। 2017 तमे वर्षे मम मनसि एवम् आगतं यत् तन्त्रज्ञानसाहाय्येन वयं शास्त्रे विद्यमानं यद् ज्ञानं तत् समाजाय वयं नयामः, अस्माकं नेतव्यं। किञ्च शास्त्र अध्ययन अध्यापनमपि तन्त्रज्ञानस्य साहाय्येन इतोपि सुकरं भवेत् इति धिया अस्माभिः प्रथमम् एवं चिन्तितं यत् किमपि नूतनं स्रष्टव्यं येन शास्त्रादि अध्ययनं संस्कृतस्य च अध्ययनं सुकरं भवेदिति। तदर्थम् अहं प्रथमं श्री रविश भट् महोदयस्य सम्पर्कं कृतवान्, यः सङ्गणकप्राध्यापकः वर्तते शृङ्गगिरौ। अनन्तरं बेङ्गलूरुस्थ प्रभात् हेगडे महोदयः, सः साफ्ट्वेर् तन्त्रज्ञोऽपि वर्तते। अस्माभिर्मिलित्वा आदौ वेदान्तशास्त्रस्य प्रस्थानत्रयमिति तन्त्रांशाः, नाम त्रयः तन्त्रांशाः अस्माभिर्निर्मिताः। प्रस्थानत्रयं नाम तत्र ब्रह्मसूत्रं, श्रीमद्भगवद्गीता, उपनिषदः। तत्र विशिष्य भगवद्गीतायाः तन्त्रांशे अस्माभिः भाष्यमपि योजितं। यं कञ्चन श्लोकं क्लिक् कुर्मः तस्य तत्सम्बद्धभाष्यम् आयाति इत्येवं रूपेण त्रयः तन्त्रांशाः प्रथमम् अस्माभिः लोकाय अर्पिताः। तदानीन्तनराष्ट्रीयसंस्कृतसंस्थानस्य इदानीन्तनकेन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिमहोदयैः एतेषां तन्त्रांशानां लोकार्पणं कृतम्। अनन्तरं 2019 मध्ये पुनः डाक्टर् श्रीकर् जी एन् महोदयस्य सम्पादकत्वे वेदान्तसारः वेदान्तपरिभाषा इति द्वयोः तन्त्रांशयोः निर्माणं कृतम्। अनन्तरं लाक्डौन् मध्ये अस्माभिः भगवद्गीतायाः सरलकन्नडभाषया मासत्रयं यावत् सामाजिकेभ्यः पाठनमपि कृतम्। एवमेव तेन साकं यूट्यूब् माध्यमे भूमापक्षतः नैकानि व्याख्यानानि प्रचालितानि सन्ति, प्रचाल्यमानानि सन्ति। तत्र आदौ मया दक्षिणामूर्तिस्तोत्रव्याख्यानम्, अनन्तरं तत्र अस्माकं श्रीगुरुभिः डाक्टर् गणेशेश्वरभट्टैः वेदान्तसारस्य विद्वन्मनोरञ्जनी
व्याख्यायाः व्याख्यानसरणिरारब्ध अनन्तरं न्यायशास्त्रे इदानीं चलति तत् न्यायशास्त्रे तर्कसङ्ग्रहस्य न्यायबोधिनी इति व्याख्यानं तस्य ग्रन्थस्य व्याख्यानसरणिः अनन्तरं आङ्ग्लभाषायां डाक्टर् नवीन भट्ट महोदयेन जानामहि भारतमिति व्याख्यानसरणिः इति एवं रूपेण व्याख्यानसरणयः यूट्यूब् माध्यमेन अपि इदानीं प्रचलन्तः वर्तन्ते अनन्तरं सामाजिकैः सर्वदा एतत् पृच्छते स्म वयं संस्कृतम् अध्येतुं कामयामहे इति तदनु अस्माभिः एवं चिन्तितम् एकः वर्गः सञ्चालनीयः यत्र अत्यन्तं जिज्ञासवः तेन उपकृताः स्युः तत्र संस्कृते प्राप्तप्रवेशाः स्युः इति तदर्थं मया एवं चिन्तितम् एकं शिबिरं सञ्चालनीयमिति अनन्तरम् अस्माकं भूमा गणेन साकं चर्चां कृत्वा तत्र विनयकिरणमहोदयः प्रथमं सम्पर्कितः सः गुजरात् मध्ये कार्यं करोति सः उक्तवान् अहमेव चालयामि इति अनन्तरं विश्वासमहोदयस्य सम्पर्कं कृतवान् तेनापि सर्वविधसाहाय्यं भविष्यति इति यदा विश्वासः दत्तः तदानीम् अस्माभिः अग्रे गतं गूगल् फार्म् इति तस्य रचना कृता एकस्मिन्नेव दिने 500 जनाः तत्र आवेदनं कृतवन्तः वस्तुतः अस्माकं ईदृशी प्रतिक्रिया आगच्छति इति अस्माकं कल्पना नासीत् अनन्तरं झटिति तस्मिन्नेव दिने अष्टावधानी सूर्य हेब्बार् महोदयः सम्पर्कितः यतः सः अस्मिन् कार्ये पूर्वं तेन अनुभवः प्राप्तः आसीत् सः शिबिराणि चालितवान् आसीत् अतः तमपि वयम् आयोजनसमितौ योजितवन्तः अनन्तरं सः बहुविधसाहाय्यम् आचरितवान् तत्र एवं कर्तुं शक्यते इत्यादिरूपेण साहाय्यम् आचरितवान् सोपि अत्र उपस्थितः वर्तते तस्मै सूर्य हेब्बार् महोदयाय अपि अहं स्वागतं कामये एवमेव विनयकिरणमहोदयस्तु सः आयोजनसमितौ अपि आसीत् किञ्च शिक्षकत्वेन रूपेणापि सः स्वसमयं दत्त्वा कार्यं कृतवान् अस्ति तस्मै अपि भूमापक्षतः अहं स्वागतं कामये इत्थं तत्र जनानां सङ्ग्रहणं जातम् आवेदनं प्राप्तं किन्तु कथं निर्वहणं कर्तव्यं कतिधा भागः कर्तव्यः इति जिज्ञासायां पञ्चगणत्वेन रूपेण पञ्चगणाः अस्माभिः निर्मिताः किन्तु तत्र शिक्षकाः अपेक्षन्ते अतः तत्र सूर्यमहोदयेन अनन्तरं विनयकिरणमहोदयेन अपि च अस्माभिः मिलित्वा शिक्षकानाम् अन्वेषणं कृतं तत्र पञ्चशिक्षकाः अस्माकं कृते लब्धाः तत्र डाक्टर् तिरुमलभट्ट बेङ्गलूरु इति सः व्यासगणे शिक्षकत्वेन कार्यं कृतवान् एतेषु 15 दिनेषु अस्माभिः पञ्चगणाः निर्मिताः आसन् तेषां नामानि व्यासगणः जैमिनिगणः कपिलगणः गौतमगणः कणादगणः इति तत्र प्रथमगणे डाक्टर् तिरुमल भट् महोदयः सः सुराना कालेज् मध्ये उपन्यासकरूपेण कार्यं करोति एवमेव जैमिनिगणे श्रीगणेशभट्टः सः शृङ्गगिरौ केन्द्रीयसंस्कृतविश्वविद्यालये आचार्यपदव्यां सः पठन् अस्ति कक्षायां पठन् अस्ति यद्यपि परीक्षा समागता वर्तते तथापि सः स्वसमयं दत्त्वा अहमेतत् कार्यं करोमि इति विश्वासेन तत् कार्यमपि सः निरूढवान् अनन्तरं कपिलगणे शिक्षकत्वेन श्री गजानन् बोविकान् महोदयः मङ्गलूरुतः सः पूर्वं पाश्चात्यदेशे आसीत् सः पौरात्यदेशे वा विदेशे आसीत् सः इदानीं तु स्वयं सर्वदा सः संस्कृतकार्ये रतः अस्ति अत्यन्तम् अनुभवी अस्ति अनन्तरं गौतमगणे श्रीवेङ्कटेशयादव महोदयः बेल्लारितः सः श्रीचैतन्य महाविद्यालये सः कार्यं कुर्वन् अस्ति सः शृङ्गगिरौ एव अधीतवान् अस्ति अनन्तरं कणादगणे स्वयं श्रीविनयकिरणमहोदयः गुर्जरप्रदेशेन गुजरात्प्रदेशेन सह शिक्षकत्वेन अत्र अस्मिन् गणे कार्यं कृतवान् इत्थं पञ्चशिक्षकाः पञ्चसु गणेषु युगपत् 7 वादनतः रात्रौ 8:30 वादनपर्यन्तम् एतावन्ति दिनानि कार्यं कृतवन्तः अतः तेभ्यः सर्वेभ्योपि आयोजकसमितिपक्षतः वयं स्वागतं कुर्मः एवमेव एकैकस्मिन् गणे शिक्षकाः अपि प्राप्ताः किन्तु प्रथमदिने समस्या आगता यत् नेट्वर्क् समस्या तत्तु आन्तम् अस्माकं कृते तत् सा समस्या आसीदेव किन्तु तत् निवारणाय अस्माभिः 5 कार्यकर्तारः अन्विष्टाः प्रार्थिताश्च तत्र व्यासगणे सुश्रीः लक्ष्मीप्रिया बेङ्गलूरुतः एवमेव जैमिनिगणे श्रीगुरुकृष्णः सुश्रीः श्रीविद्या बेङ्गलूरुतः
कपिलगणेश्री निरञ्जनभट्टः अनन्तरं दिनद्वयं श्री आकाशगणे महोदयः गौतमगणेश श्रीमती शुभश्री अमेरिकातः कणादगणेश्री नागेन्द्र बी एम तुमकूरु डॉक्टर दीपक सोम्याजी हैदराबादतः ते होस्ट रूपेण नाम गूगल मीट संचालकत्वेन रूपेण अस्माकं कृते साहाय्यम् आचरितवन्तः अतः तेभ्यः अपि अहं स्वागतं कामये। अनन्तरं प्रतिदिनं अभ्यासवर्गः चालनीयः यतः आन्लैन् मध्ये यदा पाठनं भवति तदानीं सर्वेषाम् अभ्यासः पर्याप्ततया न भवति इति कृत्वा वाट्सप् ग्रूप् मध्ये एव अभ्यासवर्गं चालयितुं पञ्च छात्रस्वयंसेवकाः अस्माभिः निविष्टाः। तत्र व्यासगणे सप्तमी के एन् जैमिनिगणे श्रीवासभट्टः कपिलगणे गगना एच् वि गौतमगणे एस् जि साईश्रेय कणादगणे गीतांजलि माळवे इति पञ्च छात्रस्वयंसेवकाः प्रतिदिनम् एकैक घण्टात्मककालं यावत् ते तत्र अभ्यासं कारयन्ति स्म तेभ्यः अपि अत्र स्वागतम् अहं कामये। एवमेव तत्र इतोपि प्रतिभागिनः सन्ति शतशः प्रतिभागिनः अत्र प्रविष्टाः सन्ति तेभ्यः अपि एवमेव तत्र नैके अस्मिन् कार्ये साहाय्यम् आचरितवन्तः सन्ति तेभ्यः सर्वेभ्योपि अत्र अहं स्वागतं व्याहर्तुमिच्छामि प्रत्यक्षतः परोक्षतः च ये साहाय्यम् आचरितवन्तः तेभ्यः सर्वेभ्योपि अस्मिन् समारोहे अहं स्वागतं व्याहृत्य पुनरपि मुख्यातिथये मम नमस्कारान् विधाय मम वचनात् विरमामि। धन्यवादः। डॉक्टर विश्वनाथ हेगडे महोदयाय धन्यवादाः। अधुना पञ्चगणेभ्यः प्रतिभागिनां प्रतिभाप्रदर्शनकार्यक्रमः भविष्यति। तस्य सञ्चालनं कर्तुं साईश्रेया भगिनी प्रार्थयामि। नमस्सर्वेभ्यः। प्रतिभाप्रदर्शनकार्यक्रमः अधुना प्रारभ्यते। प्रतिभाप्रदर्शनकार्यक्रमे भवतां सर्वेषामपि हार्दं स्वागतम्। इदानीं व्यासगणस्य कार्यक्रमः आरभ्यते। तत्रादौ अनुभवकथनं वक्तुम् आगच्छति मित्रा नवीन्। तामहं स्वागतीकरोमि। हरि ओम्। मम नाम मित्रा नवीन्, व्यासगणस्य छात्रा। डॉक्टर विश्वास महोदयस्य डॉक्टर विश्वनाथ महोदयस्य च कृते नमस्कारः। संस्कृतं देवभाषा, भाषाणां माता संस्कृतभाषा। भूमा संस्कृतवर्गं भूमा परिवारं प्रति आगतवती इति मम सौभाग्यम् इति चिन्तयामि। वयं सर्वे डॉक्टर विश्वनाथ महोदयस्य कृते धन्यवादं समर्पयामः। वयं सर्वे व्यासगणस्य छात्राः अस्माकं अध्यापकः तिरुमल महोदयस्य कृते धन्यवादः। सः पाठान समये उत्तम उदाहरणानि उक्त्वा चित्राणि दर्शयित्वा वदन्तु वदन्तु सम्यक् समीचीनं सन्देहः मास्तु इति उक्त्वा अस्माकम् उत्साहम् अधिकं कृतवान्। सप्तमी भगिनी अपि अभ्यासवर्गम् इमोजीस् द्वारा कारयित्वा अस्माकम् अभ्यासं कारितवती। शान्ता भूत्वा अन्यद् उदाहरणं वदन्तु इति उक्त्वा अस्माकं संस्कृते प्रेमनः वर्धनं कृतवती। तस्याः कृतेपि धन्यवादाः। विज्ञानिनः, अध्यापकाः, वैद्याः, वर्तकाः, तन्त्रज्ञः, मातरः, गृहिण्यः, वयं सर्वे मिलित्वा एकस्मिन् गणे चतुर्दशदिनानि एकस्मिन् एव कर्मणि मिलित्वा पठितवन्तः। मम गृहे अहं पुत्रस्य कृते मृगाणां नामानि पठितवती। सः इदानीं तत् सर्वं जानाति। मम पत्युः कृते शाखानां नामानि, भोजनपदार्थानां नामानि संस्कृतेन एवं वदामि। एतावत् अनुभवः पठान् श्रुत्वा वयं सर्वे इतः परं संस्कृते सम्भाषणं, संस्कृतेन अध्ययनं कृतुम् इच्छामः, वयं कुर्मः अपि। एषः अस्माकं सङ्कल्पः। एषा मम अन्तिम आवेदना भवन्तः भूमापक्षतः।
शालासु अपि एतादृशं वर्गं कुर्वन्तु, तत्र छात्राः संस्कृते वार्तालापं कुर्वन्ति, अस्माकं भाषाय रक्षणं भवति। धन्यवादः। सम्यक् अनुभवकथनं कथितवती मित्रा नवीन भगिन्यै अहं धन्यवादं व्याहरामि। सम्प्रति अस्माकं पुरतः नाटकं प्रदर्शयितुं आगच्छन्ति प्रवीण गोपीनाथः, मंजुनाथः, संध्या, स्नेहा, ईशन, वेंकट एवं च श्रीलता। एतेषां सर्वेषामपि अहं स्वागतीकरोमि। शुभ मध्याह्न, अहम वेंकटरामन अस्मि अस्मि। अद्य गुरुशिष्यानां नाटकं आरभ्यते, दशोऽष्टमसि। प्रिय शिष्याः सर्वे आगताः किम्? समीचीनं शिष्याः, अद्य अनध्ययनमस्ति, भवतां पाठः नास्ति। सत्यं वा? आम्, परन्तु अन्यदेकं कार्यं सूचयामि। किं तत् गुरु? वदामि, सावधानं शृण्वन्तु। पार्श्वार्थे ग्रामे अद्य संस्कृतोत्सवः प्रचलति, भवन्तः सर्वे तत्र गत्वा संस्कृतोत्सवं दृष्ट्वा सायंकाले प्रत्यागच्छन्तु। अहो भाग्यं, महान् सन्तोषः, वयं सर्वे इदानीं गच्छामः। परन्तु बहु जागरूकतया गन्तव्यं, यतः अहं भवतां बुद्धिमत्तां जानामि। वयं बहु जागरूकाः भवामः गुरु। भवतु, सर्वे मिलित्वा एव गच्छन्तु। तदैव अस्तु गुरु। तथापि एतेषां मन्दमतीनां विषये इतोपि मम विश्वासः नास्ति, अहम् अतः एवं करोमि, सर्वे शिष्याः तिष्ठन्तु पङ्क्तिशः, एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश, पश्यन्तु भवन्तः दशजनाः सन्ति, मध्ये मध्ये परिशीलयन्तु सर्वे जनाः आगताः वा कोऽपि चितः वा इति। अवश्यं परिशीलयामः गुरु, वयं गच्छामः। शुभं भवतु। भोः सर्वे शीघ्रम् आगच्छन्तु, नो चेत् विलम्बः भवति। आगताः भोः, आगताः। वयं सर्वेपि स्मः किल? स्मः, कः संशयः? परन्तु मित्राणि, वयम् इदानीम् एव नदीं त्यक्त्वा अग्रे आगतवन्तः, तत्र सर्वे नदीं तीर्णवन्तः वन्तः वा इति मम संशयः। ममापि सः एव संशयः। अतः एव गुरुः उक्तवान् अस्ति, मध्ये मध्ये सर्वे सन्ति वा इति परिशीलयतु इति। सत्यं, दशजनाः अपि स्मः वा इति इदानीं परिशीलयामः। मित्राणि, भवन्तः परिशीलयामः, इदानीं परिशीलयामः। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव, दशमः कः? सत्यं खलु, दशमः कुत्र गतः? भोः, भवान् गणनां सम्यक् न जानाति, आगच्छतु अहं गणयामि। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव, सत्यं खलु, दशमः कः? नवजनाः एव सन्ति। तर्हि दशमः कः? सः कुत्र गतः? अत्र एव स्यात्, एतेषु एव स्यात्, एतेषु दशमः कः? भोः, कः कोलाहलः? भवता समस्यां किम्? भोः, गुरु आदेशानुसारं वयं दशजनाः संस्कृतोत्सव प्रस्थिता, पश्यतु नवजनाः एव स्मः। हा हन्ता, कथम् एव वदन्ति एषः? भोः, सर्वे सन्तु किल? सर्वे सन्ति किल? नहि नहि, पश्यतु अहमेव गणयित्वा दर्शयामि। एकं द्वे त्रीणि चत्वारि पञ्च षट्
सप्त अष्ट नव नव जनाः एव स्मः दशमः कुत्र गतः भवत् अहं गणयामि अहं गणयित्वा दर्शयामि सर्वे पंक्तिशः तिष्ठन्तु एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव भवान् एव दशमः यः दशमस्य अन्वेषणं करोति सः एव दशमः भवान् एव दशमः मित्राणि एष एव लोकस्य व्यवहारः एवमेव वयम् आत्मनः अन्वेषणं कुर्वतः भवामः विषयः देहः इन्द्रियाणि प्राणाः मनः बुद्धिः अहंकारः चित्तम् अज्ञानम् इत्येतेषु अन्यतमः एव आत्मा स्यात् इति चिन्तयन्तः वयं तत्र एव तस्य अन्वेषणं कुर्मः परन्तु वयं न जानीमः यत् यः अन्वेषणं करोति स एव आत्मा स एव परमं ब्रह्म शुभम् धन्यवादः नाटकं प्रदर्शितवद्भ्यः व्यासगानसदस्येभ्यः मम धन्यवादाः सम्प्रति जैमिनीगणस्य कार्यक्रमः प्रारभ्यते तत्रादौ स्व अनुभवकथनं वक्तुम् आगच्छति डी एस् शुभश्री तामहं स्वागतीकरोमि सर्वेभ्यः नमस्कारः मम नाम शुभश्री अहम् अस्मिन् संस्कृतसम्भाषणशिबिरे भागं गृहीतवती एतत् शिबिरं बहु सम्यक् आसीत् इदानीम् अहं किञ्चित् वक्तुं शक्नोमि पूर्वं किञ्चिदपि न जानामि स्म इदानीं तथा नास्ति एतादृशे अग्रे भवति चेत् मादृशानां बहु उपयोगः भवति अस्य शिबिरस्य आयोजकेभ्यः भूमा लैब् जनेभ्यः कृतज्ञतां समर्पयामि शिबिरे अस्माकं संस्कृतम् अत्यन्तसरलतया पाठितवद्भ्यः एवमेव शिबिरस्य विषये मम अभिप्रायः वक्तुम् अवकाशः दत्तवद्भ्यः श्रीगणेशभट् महोदये धन्यवादां समर्प्य अहं विरमामि धन्यवादः अनुभवकथनं कथितवती शुभश्री भगिन्यै अहं धन्यवादं समर्पयामि इदानीं नाटकम् अस्माकं पुरतः प्रस्तोतुम् आगच्छन्ति महती एवञ्च महालक्ष्मी तयोः अहं स्वागतीकरोमि महालक्ष्मी महोदय अन्म्यूट् करोतु श्रीगणेशः अन्म्यूट् करोतु हरिओं
धन्यवादः। नाटकं प्रदर्शितवद्भ्यः महती महालक्ष्मी भगिन्योः धन्यवादं व्याहरामि। इदानीं कपिलगणस्य कार्यक्रमः भवति। तत्रादौ स्वानुभवकथनं वक्तुम् आगच्छति नीलिमा शर्मा। अहं तां स्वानुभवकथनं वक्तुम् आह्वयामि। हरिः ओम्। नमस्सर्वेभ्यः। सुप्रभातम् च। अहम् अस्मि नीलिमा शर्मा। अहं नवम कक्षायां पठामि। अहं मम अनुभवं वक्तुम् अत्यन्तं सन्तोषम् अनुभवामि। इतः पूर्वम् अहं बहुषु वर्गेषु भागं स्वीकृतवती आसम्, किन्तु एषः वर्गः मम हृदयमेव स्पर्शितः। किमर्थम् इति चेत् सर्वाः कक्षाः अद्भुतमेव आसन्, यतः ताः सर्वाः कक्षाः गजाननमहोदयस्य सुन्दरेण अर्थविवरणेन, गीतगायनेन, कथाकथनेन, उदाहरणैः च पूरिताः आसन्। महोदयः सर्वेषां पदानाम् अतिसरलतया अर्थविवरणं दत्त्वा संस्कृतं सरलम् इति अवगन्तुं सहायं कृतवान् अस्ति। अस्माकं कपिलगणे तु सर्वे शिक्षकाः सह छात्राः उत्तमं सहकारं दत्तवन्तः सन्ति। गगना भगिन्याः पुनरावर्तनकक्षाः अपि अति उत्तमाः आसन्। वर्णानाम् उच्चारणं कथं करणीयम् इति सा उत्तमया पाठितवती। अन्ते अहं विश्वनाथमहोदयाय मम कृतज्ञताम् अर्पयितुम् इच्छामि, येन कारणेन अहम् अस्मिन् कपिलगणे योजना अस्मि। महोदयस्य गणस्य सेवाकार्यं तु अद्भुतमेव। भूमा शिक्षकगणः तस्य सर्वेषु पुण्यकार्येषु सफलतां प्राप्नुयात् इति अहं प्रार्थये। किन्तु विषादस्य विषयः एषः अस्ति यत् वर्गानन्तरं भूमा कपिलगणतः
मम वियोगः भवति तथापि अत्र सन्तोषस्य विषयः अस्ति यत् भूमागणस्य सहायेन संस्कृतं सरलम् इति वयं सर्वे ज्ञातवन्तः वर्गानन्तरम् अहं मया साकं ज्ञानस्य भण्डारमेव नेष्यामि यत् मम मनसि सदा भवेत् सर्वेभ्यः शिक्षकेभ्यः सर्वेभ्यः आयोजकेभ्यः सर्वेभ्यः अतिथिजनेभ्यः तथैव सर्वेभ्यः छात्रेभ्यः मम हार्दं धन्यवादं समर्प्य अहं विरमामि जयतु संस्कृतं जयतु भारतं जयतु मनुकुलं धन्यवादाः अनुभवकथनं कथितवत्यै नीलिमा शर्मा भगिन्यै अहं धन्यवादं व्याहरामि सम्प्रति नाटकम् अस्माकं पुरतः प्रदर्शयितुम् आगच्छन्ति धन्यश्री प्रेमा एवञ्च राकेशः एतेषां सर्वेषामपि अहं स्वागतीकरोमि हरि ओम आरंभ अनम्यूट करो तो अनम्यूट करो तू अनम्यूट हरि ओम कथम सन्ति भवन्तः सर्वे बहुकालानन्तरं दर्शनम् अभवत् अहं सम्यक् अस्मि भवती कथम् अस्ति लॉकडाउन दिनानि कथं व्यतितानि धन्यश्री मित्राणि अहम् अतीव संतुष्टा अस्मि भवतः सर्वान् मिलित्वा बहुकालानन्तरं भवतां संस्कृतकक्षायाः कथं प्रचलन्ति अहो अहं भवत्यै बहु कृतज्ञा अस्मि यतः भवती एव वर्गस्य विषये सूचितवती वर्गः तु अतीव उत्तमः अस्ति सत्यमेव कक्षायाः तु अद्भुताः अभिरुचिवर्धकाः च सन्ति इदानीं वयम् अत्र सम्मिलताः स्मः अतः अध्ययनस्य विषये चर्चां कुर्मः ततः पूर्वं भवती एकं स्पष्टं करोति वा धन्यश्री अष्टाध्यायी ग्रन्थः केन लिखितः अस्ति आम् अष्टाध्यायी ग्रन्थः तु पाणिनिमुनिवर्येण लिखितः अस्ति यः महोदयः देवनागरी लिपिं विश्वे सर्वत्र प्रसारितवान् तथैव महेश्वरसूत्रम् अपि तस्य महोदयस्य एव योगदानं वर्तते यत् अस्य गीर्वाणभाषायाः आधाराः वर्तते तेन महोदयेन प्रत्याहारः अपि रचिताः सन्ति येषां सहायेन जनाः सरलतया संस्कृतेन सम्भाषणं कर्तुं शक्नुवन्ति भवतु नाम विषयं प्रति आगच्छाम प्रथमतः अहं धातुनाम अध्ययनं कृतवान् अस्मि तथैव पदनाम अर्थेन अपि अधीतवान् अस्मि तानि पदानि नित्ये जीवने अस्माभिः उपयुज्यन्ते यथा सुप्रभातं क्षम्यतां राम राम इत्यादिः प्राचीनकाले अस्माकं संस्कृतवाङ्मयं वैभवं च कथमासीत् इति कोऽपि सूचयति वा धन्यश्री सः तु महान् विषयः केषाञ्चित् ग्रन्थानां नामानि अहं जानामि यथा भासस्य स्वप्नवासवदत्ता कालिदासस्य रघुवंशं कुमारसम्भवम् इत्यादयः एते ग्रन्थाः अति अद्भुताः इति मया श्रुतमस्ति सत्यम्
अहमपि रघुवंशं पठितुं प्रारब्धवान् अस्मि। मम प्रथमः संस्कृतग्रन्थः। सूचनायाः कृते धन्यवादाः। अद्य आरभ्य अहमपि पठामि। अहं किञ्चन सुभाषितं स्मरामि यत् पिबन्ति नद्यः स्वयमेव नाम्बः, स्वयं न खादन्ति फलानि वृक्षः, नादन्ति सस्यं कलुवारि वाहाः, परोपकाराय सतां विभूतिः। अहम् एतस्य अर्थं जानामि। जीवने सर्वदा साहाय्य हस्तस्य बहु आवश्यकता अस्ति। इदानीं समयः सपादसप्तवादनम्। श्वः मिलामः। राम राम। राम राम। राम राम। धन्यवादः। नाटकं प्रदर्शितवद्भ्यः कपिलगणसदस्येभ्यः अहं धन्यवादं व्याहरामि। अग्रे प्रतिभाप्रदर्शनकार्यक्रमस्य सञ्चालनं गीताञ्जलिभगिनी करोति। सर्वेभ्यः मम धन्यवादाः। सर्वेभ्यः नमस्कारः। सम्प्रति चतुर्थस्य गौतमगणस्य अवसरः प्रतिभाप्रदर्शनार्थम्। तत्र सर्वप्रथमम् अनुभवकथनम्। पञ्चदशदिनात्मके अस्मिन् संस्कृतवर्गे पाखी बन्सल् महोदयानां कः अनुभवः इति वयं सर्वे इदानीं शृण्मः। अहं तान् प्रार्थये आगत्य स्वानुभवं कथयन्तु इति। सर्वेभ्यः नमो नमः। मम नाम पाखी बन्सल्। अहं नववर्षीया बालिका तथा गौतमगणस्य छात्रा अस्मि। विश्वनाथ महोदयं तथा भूमायाः कृते अहं बहु धन्या अस्मि। भूमायाः सहकारेण एव वयं सर्वे सम्भाषणशिबिरे भागं गृहीतवन्तः। एतस्मात् शिबिरात् पूर्वम् अहं किञ्चिदपि संस्कृतं न ज्ञातवती। संस्कृतं मम नूतनविषयम् एव आसीत्। एतस्मात् कारणात् शिबिरस्य प्रथमदिवसे मम किञ्चित् कठिनम् अभवत्। तदनन्तरं वेङ्कटेश महोदयस्य उदाहरणसहित पाठनं संस्कृतभाषां सरलाम् अकरोत्। वेङ्कटेश महोदयस्य सरल उदाहरणानि, स्लैड् चित्राणि, एनिमेशन् उदाहरणानि बहु सहायकानि अभवन्। सः अस्माकं कृते अपि उदाहरणानि वक्तुं कथयति स्म। एतत् मम कृते बहु सहायी अभवत्। जयभगिन्याः अभ्यासकक्षा अपि उत्तमा आसीत्। अहं प्रतिदिनमपि कक्षायां भागं गृहीतवती। गीतानि, शब्दानि, सरलवाक्यानि, सङ्ख्यानि च बहु सरलतया वयं सर्वे पठितवन्तः। अद्य अहं किञ्चित् वाक्यानि वदामि चेत् तत्सर्वं शिबिरात् एव पठितवती। इतोपि संस्कृतं पठितुम् इच्छामि। संस्कृतभारतीं, भूमां, गुरून् एवं च सर्वेभ्यः मम धन्यवादाः। बहु सम्यक्। धन्यवादाः पाखी। अनुभवकथनानन्तरम् इदानीं मधुरगीतं श्रावयितुम् आगच्छति श्रीवल्ली। तान् अहम् आह्वयामि। नमस्कारः। हे गजमुखः गणपतिः ते नमोऽस्तु ते। यः विश्वासः करोति तः त्वमेव कल्पतरुः। हे गजमुखः गणपतिः ते नमोऽस्तु ते। यः विश्वासः करोति तः त्वमेव कल्पतरुः। भाद्रपद शुक्लस्य चतुर्थदिनं त्वं गृहे गृहे आगत्य सर्वं रक्षतु। भाद्रपद शुक्लस्य चतुर्थदिनं त्वं गृहे गृहे आगत्य सर्वं रक्षतु। तव सन्निधानाय शिरेण नत्वा पृच्छे भक्तायाः त्वमेव दया सिन्धुः। हे गजमुख कः गणपतिः ते नमोऽस्तु ते। यः विश्वासः करोति तः त्वमेव कल्पतरुः, त्वमेव कल्पतरुः। धन्यवादः। धन्यवादाः श्रीवल्ली भगिनी। सम्प्रति वयं वार्ताः शृण्मः। पश्यामः प्रवाचकः अमितदुर्गापालः तथा प्रतिनिधि शुभश्री
किं वदन्तः सन्ति इति तान् अहं प्रार्थये स्वप्रस्तुतिं प्रदर्शयन्तु इति. सम्प्रति वार्ता श्रूयन्ताम् प्रवाचक अमित दुर्गापाल तथा प्रतिनिधि शुभश्री च. भूमा लैब संस्था संस्कृत भारत्या सहकारेण करोना लॉकडाउन मध्ये संस्कृत संभाषण शिविरं चालयति. अंतिम दिनस्य कार्यक्रमस्य आरंभम इदानीम् अभवत्. निस्वार्थ रूपेण ज्ञान दानार्थं प्रचालितस्य अस्य शिविरस्य समारोह कथं प्रचलति इति तत्रत्यः अस्माकं प्रतिनिधिं श्रुण्मः. हरिः ओम्. संस्कृत भारत्याः अखिल भारत शिक्षण प्रमुखः डॉक्टर विश्वास हेगडे महोदयः एवं शिबिरस्य संघाटकाः प्रचालकाः अत्र उपस्थिताः. छात्राणां प्रतिभा प्रदर्शनम् अपि गंभीरम् अस्ति इति वृत्तान्तः. धन्यवादः सुभाषी महोदयः. क्रीडा वार्ता. आगामी शनिवासरे आईपीएल क्रीडाया आरंभः भविष्यति. करोना भयेन अस्माकं प्रतिनिधि तत्र न गच्छति. अन्तिमे एका वार्ता इदानीम् आगता अस्ति. बेंगलुरु नगर मध्ये 50,000 रूप्यकाणां चौर्यम् अभवत्. किं वृत्तान्त इति शृण्मः. आम् अमित दुर्गापाल महोदय. अत्र एकस्मिन् गृहे प्रीतिभोजनार्थं धनपत्राणाम् अलङ्कारं कृतवन्तः आसन्. चोराः तान् चोरितवन्तः, परन्तु किमपि नष्टं न अभवत्. ते रूप्यकाः पुरातन 1,000 रूप्यकाणां धनपत्राणि आसन्. एवम् आरक्षकाः इदानीं तान् चोरान् अन्वेषणं कर्तुं न निश्चितवन्तः इति वृत्तान्तः. धन्यवादः. अस्तु, धन्यवादः. उभयोः कृते धन्यवादाः. अहं गौतमगणस्य कृते धन्यवादं व्याहरामि. बहु सुन्दरतया प्रतिभा प्रदर्शितं तैः. सम्प्रति पञ्चमश्च अन्तिमश्च गणः गणादगणः, तेषां प्रतिभा प्रदर्शनं दृष्ट्वा वयम् आनन्दम् आस्वादयामः. तत्र पूर्वं गणादगणः सम्भाषणवर्गस्य कक्षां प्रदर्शयति. तस्मिन् समीक्षा शुभश्री च शिक्षिकयोः पात्रं निर्वहतः. अन्ये प्रीति, ईशा, सौमल्या, दीपकश्च छात्राः सन्ति. पश्यामः तेषां कक्षा कथं प्रचलति इति. प्रारम्भं कुर्मः. पठत संस्कृतं, वदत संस्कृतं, लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि. हरि ओम्. चषकः अस्ति. चषकः अस्ति. कः अस्ति? चषकः अस्ति. चषकः अस्ति. जलं नास्ति. चषकः अस्ति. जलं नास्ति. वाक्यानि वदन्तु. शिरम् अस्ति, बुद्धिं नास्ति. द्रोणी अस्ति, जलं नास्ति. मम मस्तिष्कम् अस्ति, परन्तु बुद्धिः नास्ति. नेत्रद्वयम् अस्ति, उपनेत्रं नास्ति. हा, सम्यक् अस्ति, उत्तमम्. इदानीं सप्तप्रश्नवाचकः शब्दाः सन्ति खलु. किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थं? प्रश्नान् पृच्छन्तु. मम राष्ट्रस्य पुरातननामं किम्? प्रश्नवाचकशब्दाः प्रश्नान् पृच्छन्तु. मम राष्ट्रस्य पुरातननामं किम्? अस्माकं राष्ट्रस्य पुरातननामं भारतम्.
समीचीनम् भवत्याः पुत्री उद्योगार्थं कुत्र गच्छति मम पुत्री विदेशे अस्ति उद्योगं तत्र एव करोति भवत्याः कति दन्ताः सन्ति मम दन्तस्य किमर्थं भवती चिन्तयति अहं दन्तवैद्या अस्मि जनार्थं पृच्छामि मम त्रिंशत् दन्ताः सन्ति द्वयं नष्टम् अभवत् चित्रमन्दिरस्य उद्घाटनं कदा भविष्यति महोदये उद्घाटनं कदा भविष्यति इति अहं न जानामि भवती स्वयं वदतु अहमपि न जानामि यवनराजः कुतः भारतम् आगतवान् यवनराजा अरबदेशतः भारतम् आगतवान् समीचीनम् इदानीमपि भवत्याः सौन्दर्यं कथं रक्षति सौन्दर्यस्य रहस्यं फेर् अण्ड् लव्ली अस्ति भवान् अपि स्वीकरोतु अहं न स्वीकरोमि भवती प्रातःकाले शीघ्रं किमर्थम् उत्तिष्ठति परश्वः मम परीक्षा पठनार्थं शीघ्रम् उत्तिष्ठामि इदानीं मम कार्यम् अस्ति इतः परं मम भगिनी पाठयति राम राम नमो नमः अधुना अहं प्रश्नं करोमि यदा वृष्टि भवति तदा मयूराः नृत्यति इदानीं वाक्यानि वदन्तु यदा यदा हि धर्मस्य ग्लानि भवति भारतः अभ्युत्थान धर्मस्य तदात्मानं सृजाम्यहम् इति श्री भगवान् उक्तवान् अस्तु यथा राजा तथा प्रजा वाक्यम् अस्ति यदा वृष्टि भविष्यति उद्घाटनं करिष्यामि अस्तु अग्रे गच्छामः यद्यपि संस्कृतं न पठामि तथापि संस्कृतं वक्तुं शक्नोमि इदानीं वाक्यानि वदतु यद्यपि प्रतिदिनं योगासनं करोमि तथापि स्थूला एव अस्मि यद्यपि मम समीपे धनं नास्ति तथापि शॉपिंग करोमि शॉपिंग कथं करोति पति अस्ति खलु सः एव मम क्रेडिट कार्ड अस्तु अस्तु समयः अभवत् कक्षां समापयामि धन्यवादः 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 बहु सम्यक् धन्यवादाः सर्वेभ्यः सम्प्रति अहं निरञ्जन कुमार महोदयान् प्रार्थये स्वानुभव कथनं कुर्वन्तु नमः सर्वेभ्यः मम नाम निरञ्जन कुमारः अहं सिविल सेवा परीक्षायां सन् 99-99 ख्रीष्टाब्दे उत्तीर्णः अभवम् तदुपरांत गत 20 वर्षेभ्य भारत सर्वाकरस्य रक्षा मंत्रालये अधीन कार्यं
करोमि स्म। अहम् दश कक्षा पर्यन्तं संस्कृतस्य अध्ययनम् अकुर्वम्। तत् वर्ष सप्तशीति उत्तर नवदशशततमे आसीत्। यद्यपि अहम् सर्वेषु विषयेषु सर्वाधिक अंकः संस्कृतेव प्राप्तवान्, तथा अहम् धाराप्रवाहेन संस्कृतं न वक्तुं शक्नोमि स्म। गतवर्षे अहम् लोकसभा मध्ये सारंगी महोदयस्य संभाषणं श्रुतवान्। विषय आसीत् केन्द्रीय संस्कृत विश्वविद्यालयस्य निर्माणम्। तत् भाषणम् अति सुन्दरं रुचिकरं च आसीत्। मम जीवने तत् संभाषणं प्रथमं संस्कृत भाषायाम् आसीत्। इतः लोकसभायां पूर्वं संस्कृत भाषणं न श्रुतवान्। अहम् अनुकरण कर्तुं प्रयासं करोमि इति निर्णयम् अकुर्वम्। दैव कारणतः गतमासे अहम् फेसबुक माध्यमेन भूमासंगठनस्य नाम श्रुतवान्। अहम् अनुक्षणम् आवेदनं कृतवान्। प्रथम दिवसे एव कक्षायां बहु ज्ञानार्जनम् अभवत्। विनय किरण महोदयेन वयं पाठिताः। तस्य शिक्षणपद्धतिः अत्यन्त रोचकः अस्ति। संस्कृतभाषायाः अध्ययनम् अति दुष्करम् अस्ति इति सामान्यजनाः वदन्ति, किन्तु विनय किरण महोदयेन दुष्करः विषयः अपि सुलभः कृतः। कक्षा आरम्भे समये प्रार्थना भवति, वयम् उच्चैः गायामः। सर्वे जनाः प्रश्नं कृत्वा उत्तरं प्राप्य सर्वदा सन्तुष्टाः भवन्ति स्म। कक्षायां छात्राः नानाप्रकारक वाक्यानि वदन्ति स्म। कदाचित् विनोदवार्तालाप अपि अभवत्। सर्वेषां ज्ञानं लभते स्म। छात्राः अध्यापकः च आनन्दस्य अनुभवं कुर्वन्ति स्म। छात्राः आजीवनं न विस्मरिष्यन्ति इति मम निश्चयमतः अस्ति। अहं भारतीय प्रौद्योगिकी संस्थानस्य एकस्मिन् संस्कृत कार्यक्रमे प्रवेशार्थं परीक्षायाम् उपस्थितः अभवम्। अहं सम्यक् रूपेण उत्तर वक्तुं शक्नोमि स्म, यतः अहं भूमायाः कक्षायाम् अध्ययनं करोमि स्म। सर्वे छात्राः भूमा संघटनं वारं वारं धन्यवादं वक्तुम् इच्छन्ति। धन्यवादः विनय किरण महोदय, धन्यवादः भूमा। जयतु भूमा संस्था, जयतु संस्कृतं, जयतु भारतं। धन्यवादः। धन्यवादाः निरञ्जन महोदय। सर्वैः गणैः बहु सम्यक्तया प्रतिभा प्रदर्शनं कृतम्। अन्ते पुनः एकवारं सर्वेभ्यः धन्यवादाः। साई श्रेया भगिन्यै तथा च गीतांजलि मालवे भगिन्यै धन्यवादाः। अधुना अस्य समापन समारोहस्य मुख्य अतिथि महोदयं संस्कृत भारत्याः अखिल भारत शिक्षण प्रमुखं डॉक्टर एच आर विश्वास महोदयं प्रार्थयामि यत् तद्बोधनेन अस्माकं कृते मार्गदर्शनं करोतु इति। सर्वेभ्यः नमः। श्रूयते वा? आम् महोदय, श्रूयते। आम् श्रूयते, श्रूयते, श्रूयते। मम अत्यन्तं सन्तोषः भवति यतः भवन्तः सर्वेपि स्वकीयम् अनुभवं सरलसंस्कृतेन उक्तवन्तः। नाटकादीनां प्रदर्शनं कृतवन्तः। सर्वे उक्तवन्तः पञ्चदशदिनपूर्वम् अहं संस्कृतं किञ्चिदपि न जानामि स्म। वस्तुतः मम भवतां वचने विश्वासः एव नास्ति। इत्युक्ते ये किञ्चिदपि संस्कृतं न जानन्ति स्म तादृशाः अपि दशदिनाभ्यन्तरे एव
संस्कृतस्य अभ्यासं कृत्वा एवं सम्यक् कार्यक्रमस्यापि प्रस्तुतिं कुर्वन्ति इत्युक्ते एषः महान् विशेषः अस्ति। तदर्थं अहं प्रथमं सर्वानपि भवतः अभिनन्दामि। एकया दृष्ट्या चिन्त्यते चेत् भारतीयानाम् अस्माकं संस्कृतशिक्षणम् इत्युक्ते नूतनस्य विषयस्य शिक्षणं न। किमर्थम् इति चेत् अस्माकं रक्ते एव संस्कृतम् अस्ति। भारते जन्म प्राप्तवताम् अस्माकं मातृभाषा भिन्ना भिन्ना अस्ति। अहं जानामि मराठीभाषा स्यात्, हिन्दी स्यात्, कन्नडं स्यात्, तेलुगु स्यात्, या कापि भारतीयभाषा स्यात्, तासु सर्वासु भाषासु संस्कृतम् अस्ति एव। प्रमाणं किञ्चिदधिकं किञ्चित् न्यूनं, किन्तु सर्वासु भाषासु संस्कृतम् अस्ति एव। दैनन्दिनजीवनेपि वयं बहून् संस्कृतशब्दान् वदामः एव, किन्तु कदाचित् ते संस्कृतशब्दाः इति वयं न जानीमः। एवम् इदानीमेव अस्माकं शरीरे, रक्ते, कणे कणे अपि संस्कृतम् अस्ति एव। तस्य बहिः प्रकाशनस्य अवकाशः नासीत्, अवसरः नासीत्। इदानीं वयं सर्वे पञ्चवर्गेषु भागं स्वीकृतवन्तः। तत्र ये शिक्षकाः पाठनं कृतवन्तः, विनयकिरणः स्यात्, तिरुमलः स्यात्, गजाननः स्यात्, एवम् अन्ये पञ्चजनाः ये शिक्षकाः आसन् ते एतावदेव कार्यं कृतवन्तः। अस्माकं मनसि अन्तरङ्गे विद्यमानं संस्कृतं बहिः आनीतवन्तः। अन्तः यदासीत् तदेव प्रकाशितम् अभवत्। अन्यत् उदाहरणं वदामः, अग्निस्फुलिङ्गः अस्ति, तदुपरि भस्म आच्छन्नम् अस्ति। भस्म अस्ति चेत् अग्निः अस्ति इति न ज्ञायते। एते शिक्षकाः समीपमागत्य उफ् इति कृतवन्तः, भस्म दूरं गतम्, अग्निः प्रकाशितः अभवत्। एवमेव पूर्वम् अस्मासु यत् संस्कृतम् आसीत् तस्य प्रकाशनम् एते शिक्षकाः कृतवन्तः, तदर्थं साहाय्यं कृतवन्तः। अतः तेषां निमित्तं तथैव वर्गस्य आयोजनं कृतवती भूमा नाम्नी संस्था, तस्याः निमित्तञ्च वयं सर्वेपि धन्यवादान् समर्पयामः एव। यथा भवन्तः आरम्भे उक्तवन्तः, पञ्चदशदिनपूर्वं वयं दूरात् संस्कृतं संस्कृतम् इति एकं शब्दं श्रुतवन्तः स्याम। पूर्वम् अस्माकं मनसि संस्कृतम् इत्युक्ते कीदृशं चित्रमासीत्? प्रायः सर्वेषां मनसि संस्कृतम् इति वदति चेत् झटिति देवालयस्य स्मरणं भवति, अथवा संस्कृतम् इत्युक्ते महापण्डितः कश्चन अस्ति तस्य स्मरणं भवति। संस्कृतम् इत्युक्ते तत्र महत् व्याकरणमस्ति,
संस्कृतं सरलं नास्ति इति भयं भवति। निरंजन महोदय यथा उक्तवान् विद्यालये वयं संस्कृतं पठितवन्तः स्मः चेदपि संस्कृतं इत्युक्ते रामः रामो रामः रमा रमे नमः एवमेव एकं चित्रं भवति। वयं वस्तुतः संस्कृतस्य समीपं न गतवन्तः आस्म। अतः संस्कृतस्य विषये अस्माकं मनसि अन्यदेव चित्रम् आसीत्। इदानीं समीपम् आगतवन्तः, ओ संस्कृतम् एवम् इति ज्ञातवन्तः। प्रसिद्धा एका कथा अस्ति पञ्चतन्त्रे, लघ्वी कथा, निमेषत्रये वदामि। एकः शृगालः आसीत्। एकस्मिन् दिने शृगालः आहारस्य अन्वेषणार्थम् अटति। तदा सः मध्ये दूरात् धम् इति एकं शब्दं शृणोति। किमिति न जानाति, तस्य भयं भवति। पञ्चनिमेषानन्तरं पुनः धम् इति शब्दः श्रूयते। एवं पुनः पुनः ढं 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 इति शब्दः श्रूयते। किम् इति सः न जानाति। श्रुत्वा तस्य अत्यन्तं भयं भवति, तथापि किञ्चित् कुतूहलं भवति, किम् इति पश्यामि इति। स अग्रे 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 गच्छति। तत्र पश्यति एकस्य वृक्षस्य अधः एकं महत् भेरीवाद्यम् अस्ति। तद् कथं तत्र पतितम्? किञ्चित् दिनपूर्वं सैन्यद्वयस्य मध्ये युद्धं जातमासीत्। युद्धं समाप्तं, सैनिकाः सर्वे गतवन्तः। तत्र एका भेरीम् आनीतवन्तः आसन्। भेरीं तत्रैव त्यक्त्वा ते गतवन्तः। भेरी पतिता अस्ति, पार्श्वे वृक्षः अस्ति। वृक्षस्य शाखा यदा वायुः वाति, वृक्षस्य शाखा आगत्य भेर्यां पतति, घट्टनं करोति। यदा घट्टनं भवति तदा ढम् इति शब्दः भवति, पुनः पुनः शब्दः भवति। तावत्पर्यन्तं शृगालः चिन्तितवान् भूतः अस्ति, पिशाचः अस्ति, अतः ढम् ढम् शब्दः भवति इति। यदा समीपम् आगत्य दृष्टवान् किमपि नास्ति, एका महती पेटिका इव दृश्यते, उपरि चर्म अस्ति। सः दन्तैः चर्म विदारणं कृतवान्, अन्तः पश्यति, अन्तः किमपि नास्ति, रिक्तम् अस्ति। तदा सः शृगालः वदति, पूर्वं तावदहं भीतः, किम् अस्ति इति अहं भीतः आसम्। इदानीं पश्यामि चेत् केवलं चर्म च दारु च, केवलं चर्म अस्ति, तथैव वृक्षखण्डः अस्ति, एतावदेव। एवमेव वयमपि पूर्वं संस्कृतम् इत्युक्ते महत् व्याकरणं, संस्कृतम् इत्युक्ते मन्दिरं, तत्किमपि किमपि कल्पनां कृतवन्तः आस्म। किन्तु इदानीं वयं समीपमागतवन्तः। पञ्चदशदिनानि वर्गेषु भागं गृहीतवन्तः। संस्कृतम् एतावत् सरलं वा इति अस्माकम् अनुभवः आगतः अस्ति। अत्यन्तं सन्तोषस्य विषयः। वस्तुतः लोके एतदेव कार्यं प्रथमं करणीयमस्ति। संस्कृतम् इत्युक्ते सरलम् इति भावनायाः निर्माणं करणीयम्। वयम् एतदर्थमेव प्रयत्नं कुर्वन्तः स्मः। किमर्थमिति चेत् सर्वस्य भारतीयस्य मनसि अपि मयापि संस्कृतं पठनीयम् इति इच्छा भवति एव।
केचन अवसरं प्राप्नुवन्ति केचन अवसरं न प्राप्नुवन्ति अवसरः कल्पितः चेत् अहम् अहमिकया सर्वेपि भारतीयाः संस्कृतं पठितुं धावन्तः आगच्छन्ति तत्र उदाहरणं एते वर्गाः एव डाक्टर् विश्वनाथमहोदयः आरम्भे निवेदितवान् वयम् एकं वर्गं कुर्मः इति कल्पनां कृतवन्तः गूगल् फार्म् निर्माणं कृतवन्तः दिनाभ्यन्तरे एव 500 जनाः तत्र प्रविष्टाः सः एव अस्माकम् अनुभवः कोरोना इति यः या महामारी इदानीम् आगता अस्ति सा यद्यपि कष्टम् अजनयत् तथापि संस्कृतस्य दृष्ट्या सा उपकारमेव अकरोत् भवन्तः किञ्चित् परिशीलयन्तु एतेषु 6 मासेषु संस्कृतस्य पठनस्य निमित्तं पाठनस्य निमित्तं कीदृशाः अवसराः कल्प्यमानाः सन्ति इति भवन्तः एव पश्यन्तु विश्वनाथमहोदयस्य अन्यः एकः मित्रवरः अस्ति सः सद्यःकाले फेस्बुक् मध्ये लिखितवान् आसीत् 6 संस्कृतं पठितुम् अवसरः कः अस्ति इति फेस्बुक् मध्ये अन्वेषणं कुर्मः चेत् कानिचन एव पृष्ठानि लभ्यन्ते स्म किन्तु इदानीं तत्र अन्वेषणं कुर्मः चेत् सहस्रशः प्रायः 100,000 पृष्ठानि लभ्यन्ते भिन्नभिन्नप्रकारेण संस्कृतं पठितुम् एवं संस्कृतस्य पठनस्य निमित्तं बहूनाम् अवसराणां कल्पना इदानीं जाता अस्ति भवतु वयं सर्वे एतेषु वर्गेषु आगत्य किञ्चित् स्वल्पमेव संस्कृतं पठितवन्तः किन्तु एकमेव निवेदनं करोमि आगतवन्तः संस्कृतं सरलमिति ज्ञातवन्तः ओ संस्कृतं नाम एतावत् इति वयं ज्ञातवन्तः तर्हि अपि संस्कृतं एतावत् इति तु सत्यं किन्तु संस्कृतम् इत्युक्ते एतावदेव इति न चिन्तनीयम् वयं 10 15 यत् सम्भाषणं पठितवन्तः तद् संस्कृतमेव सत्यमेव किन्तु संस्कृतमित्युक्ते एतावदेव न संस्कृतमित्युक्ते कश्चन महान् सागरः अस्ति ततः वयम् अस्माकं वर्गद्वारा एकचषकं जलमिव संस्कृतं स्वीकृतवन्तः इतोपि कियदस्ति तदपि अस्माभिः अध्येतव्यम् विश्वनाथमहोदयं वा अथवा शृङ्गगिरौ परिसरे ये पाठयन्ति तान् शिक्षकान् वा पृच्छन्तु भवन्तः ज्ञातुं शक्नुवन्ति तत्र एकं विषयं व्याकरणम् अथवा वेदान्तः अथवा अलङ्कारः अथवा मीमांसा इति एकं विषयं पठितुम् एकं जन्म न पर्याप्तम् तावत् अगाधं ज्ञानं संस्कृते अस्ति सर्वं वयं स्वीकर्तुं न शक्नुमः अस्माकं सामर्थ्यं नास्ति तावत् किन्तु स्वल्पं वा अस्माभिः ग्रहीतव्यम् अधिकम् अधिकं संस्कृतं पठनीयं तथा पठनं कर्तुं प्रारम्भं वयम् अस्मिन् वर्गे कृतवन्तः संस्कृतज्ञाः वदन्ति अस्माकं संस्कृतशिक्षणस्य आरम्भः अत्र जातः आरब्धम् उत्तमजनाः न परित्यजन्ति आरम्भः जातः अस्ति संस्कृत अध्ययनस्य आरम्भः जातः अस्ति आरब्धम् अध्ययनं वयं
अत्र एव न परित्यजामः यतः वयम् उत्तमजनाः स्मः अतः इदानीम् अभ्यासः जातः अस्ति एतस्य अनुवर्तनं वयं कुर्मः अग्रे अपि संस्कृतं पठिष्यामः तदर्थम् अवसराः सन्ति एव भूमा संस्था द्वारा अपि अवसराः सन्ति संस्कृतभारती पक्षतः पत्राचार माध्यमेन संस्कृतशिक्षणम् इत्यादि अवसराः सन्ति राजीव गांधी विद्यापीठ पक्षतः अपि अनौपचारिक रूपेण संस्कृतस्य अध्ययनं कर्तुम् अवसराः सन्ति मुक्त विश्वविद्यालयानां पक्षतः अपि संस्कृत अध्ययनस्य बहवः अवसराः सन्ति अवसराः न्यूनाः न सन्ति अवसराः सन्ति एव अस्माभिः मनः करणीयं प्रयत्नः करणीयः अतः अहम् अन्ते एतावदेव निवेदनं करोमि पञ्चदश दिनानि अत्यन्तम् आनन्देन वयं सर्वेपि वर्गेषु भागं गृहीत्वा स्वल्पं संस्कृतं ज्ञातवन्तः यत् ज्ञातं तत् वयं न विस्मरेम विस्मरणं न भवेत् इत्युक्ते अस्माभिः ज्ञातस्य उपयोगः करणीयः वयं यद् ज्ञातवन्तः तद् अन्यान् पाठयामः अन्यानपि संस्कृतपठने प्रवर्तयामः वयमपि पठन्तः अग्रे अग्रे गच्छामः अस्माकम् अध्ययनं संस्कृत अध्ययनं यशस्वी भवतु अग्रेपि वयं जीवने संस्कृतं कदापि न परित्यक्ष्यामः इत्येव अहं सर्वेषु निवेदनं करोमि वर्गस्य समारोपे एतादृशानि दशवाक्यानि वक्तुम् अवसरं ये कल्पितवन्तः विश्वनाथप्रभृतयः तेभ्यः सर्वेभ्यः पुनरपि अहं धन्यवादान् समर्प्य विरमामि नमो नमः मार्गदर्शकवचोभिः अस्मान् प्रेरितवते डाक्टर् हेच् आर् विश्वासमहोदयाय धन्यवादाः अधुना सर्वेभ्यः धन्यवादं व्याहर्तुम् आयोजकसमिति सदस्यं डाक्टर् श्रीकर जे एन् महोदयं प्रार्थयामि शारदा शारदाम्भोज वदनावदनाम्बुजे सर्वदा सर्वदा अस्माकं सन्निधिं सन्निधिं क्रियात् वन्दे संस्कृतमातरं श्रीगुरुभ्यो नमः नमस्सभायै भूमापक्षतः संस्कृतभारतीसहयोगेन पञ्चदशदिनात्मकाः पञ्च संस्कृतसम्भाषणवर्गाः सञ्चालिताः बहूनां मार्गदर्शनेन परिश्रमेण च एते वर्गाः सुसम्पन्नाः अत्र सहकृतानां समेषां स्मरणं कृत्वा तेभ्यः सम्यक् धन्यवादान् समर्पयितुम् अहमत्र समुपस्थितः अद्यतनसमारोपसमारोहस्य केन्द्रबिन्दुः डाक्टर् विश्वासमहोदयः अस्माकं ज्येष्ठः मार्गदर्शकः संस्कृतभारत्याः अखिलभारतशिक्षणप्रमुखः संस्कृताय समर्पितजीवनः अस्य वर्गस्य आरम्भतः अपि विश्वासमहोदयस्य मार्गदर्शनं अस्माभिः प्राप्तम् अद्य अस्माकं प्रार्थनामुदरीकृत्य नैकेषु कार्येषु व्यस्तः सन्नपि अस्मभ्यं समयं दत्त्वा स्ववचोभिः अस्मान् सन्मार्गे प्रेरितवान् सरलया शैल्या कथामुखेन बहून् विषयान् बोधितवान् अस्माकं सर्वेषां हृदि संस्कृतं वर्तते तस्य प्रकाशनम् अस्माभिः कर्तव्यं तत्र उपायाः के इत्यादि विषयेषु अस्मान् महोदयः प्रेरितवान् अतः तस्मै विश्वासमहोदयाय अहं भूमापक्षतः नमस्कारपूर्वकं धन्यवादं समर्पयामि अस्य अयं वर्गः आयोजनीयः इति अस्माभिः यदा चिन्तनम् आरब्धं तदानीं संस्कृतभारत्याः ज्येष्ठानां सम्पर्कः कृतः वर्गस्य स्वरूपं कथं भवेत्
शिक्षकाणाम् उपलब्धिः इत्यादि विषयेषु तेषां मार्गदर्शनं प्राप्तं संस्कृतभारत्याः शिबिर पाठसामग्री अस्माभिः प्राप्ता सा सामग्री सर्वात्मना सुन्दरी वर्तते संस्कृतभारत्याः सहयोगेन अयं वर्गः सुष्ठु अनुष्ठितः अतः संस्कृतभारत्यै अहं हार्दं धन्यवादं समर्पयामि अस्य वर्गस्य आधारस्तम्भाः भवन्ति सर्वेपि शिक्षकाः अयं वर्गः पूर्णतया अन्तर्जालमाध्यमेन अनुष्ठितः अस्माकं बहूनां अन्तर्जालमाध्यमेन पाठयितुम् अभ्यासः न भवति अनुभवोऽपि न भवति तथापि एते सर्वेपि शिक्षकाः अत्यन्तं कौशलेन उत्साहेन च सर्वान् पाठितवन्तः प्रतिभागिनाम् अनुभववचनम् अस्माभिः श्रुतं सर्वेषां प्रतिभागिनां मनसि एतेषां शिक्षकाणां विषये महान् आदरः वर्तते ते सर्वेपि शिक्षकाणां विषये अत्यन्तं सन्तुष्टाः वयमपि अत्यन्तम् उपकृताः कृतकृत्याः अतः अस्माभिः पूर्वं षट् शिक्षकाः अत्र प्रार्थिताः गजानन बोविकान् महोदयः तिरुमल हेगडे महोदयः विनयकिरण महोदयः वेंकटेश यादव महोदयः श्रीगणेश महोदयः एवं इंद्रा भगिनी अस्य वर्गस्य साफल्ये एतेषां शिक्षकाणां महद्योगदानं वर्तते अतः एतेभ्यः सर्वेभ्यः शिक्षकेभ्यः अहं भूमापक्षतः हार्दं हार्दं धन्यवादं समर्पयामि अस्माभिः वर्गः कथं चालनीयः किं कर्तव्यं कथं कर्तव्यम् इत्यादि विषये चिन्तनं कर्तुम् आदौ एका आयोजकसमिति कृता तत्र केचन सदस्याः सन्ति तत्र सदस्येषु अन्यतमः भवति सूर्य हेब्बार् महोदयः अयम् अष्टावधानी वर्तते अत्रापि सर्वेषु विषयेषु अवधानं दत्तवान् एतादृशकार्यक्रमाणाम् आयोजने तस्य महान् अनुभवः वर्तते तस्य अनुभवस्य लाभः अस्माभिः अत्र प्राप्तः अस्माकं यदा यदा अपेक्षा भवति स्म तदानीं सूर्या महोदयः अत्र सहयोगं दत्तवान् अतः तस्मै सूर्य हेब्बार् महोदयाय अहं भूमापक्षतः हार्दं धन्यवादं समर्पयामि एवमेव आयोजनसमितिसदस्याः सदस्यः भवति रवीशभट्टमहोदयः अयं सङ्गणकतन्त्रज्ञः वर्तते अस्मिन् काले तन्त्रज्ञानं विना किमपि कार्यं कर्तुं न शक्यते अस्माकं भूमायाः सर्वेषु कार्येषु तन्त्रज्ञानस्य महान् उपयोगः क्रियते तत्र सर्वत्र रवीश् महोदयस्य महद् योगदानं भवति अतः रवीश् महोदयाय अहं हार्दं धन्यवादं समर्पयामि एवमेव अस्माकं समितिसदस्यः भवति विनयकिरणमहोदयः अस्माकं गणे अयम् आल्रौण्डर् वर्तते यत्किमपि कार्यं भवतु अयं सर्वदा सिद्धः भवति सम्यक् तत् कार्यं साधयति नैकासु कलासु निपुणः वर्तते नाट्यभारती इति संस्थायाः संस्थापकः वर्तते अत्र शिक्षकरूपेण आयोजकसमितिसदस्यरूपेण बहुविधं कार्यं महोदयः कृतवान् तस्मै विनयकिरणमहोदयाय अपि अहं हार्दं धन्यवादं समर्पयामि एवमेव डाक्टर् नवीनभट्टमहोदयः उद्घाटनसत्रे एकस्य गणस्य सञ्चालनं कृतवान् तस्मै नवीनभट्टमहोदयाय अहं धन्यवादं समर्पयामि तथैव कुमार् बागिवाड् मठ् महोदयः सः संस्कृतभारतीपक्षतः पाठसामग्रीम् अत्र प्रापितवान् तस्मै महोदयाय अपि अहं धन्यवादान् समर्पयामि एवमेव अत्र पञ्चगणाः आसन् प्रत्येकं गणस्य कक्षासमये निर्वहणं कर्तुं होस्ट् रूपेण कार्यं कर्तुं केचन अस्माभिः प्रार्थिताः तत्र लक्ष्मीप्रिया भगिनी गुरुकृष्णमहोदयः निरञ्जनभट्टमहोदयः आकाशहेगडे महोदयः शुभश्रीमहोदया नागेन्द्रमहोदयः डाक्टर् दीपक सोमयाजी महोदयः एते सर्वेपि भिन्नभिन्नदेशेषु सन्ति उद्योगिनः सन्ति तथापि कक्षासमये प्रारम्भतः समाप्तिपर्यन्तमपि कक्षायाः निर्वहणं कृतवन्तः यथा शिक्षकस्य वा प्रतिभागिनां वा यथा कोऽपि बाधः न स्यात् तथा एतैः
अत्यन्तं श्रद्धया स्वकीयं सर्वं कार्यम् अविगणय्य निस्वार्थतया एतत् कार्यं सम्पादितं वर्तते। अतः एतेभ्यः कार्यकर्तृभ्यः अहं भूमापक्षतः हार्दं धन्यवादं समर्पयामि। एवमेव अस्माकं छात्र स्वयं सेवकाः तत्र गीतांजलि माल्वे श्रीवासभट्टः सप्तमी गगना साई श्रेया इति एते सर्वेपि शृंगगिरौ राजीव गांधी परिसरे छात्रा सन्ति शास्त्राध्ययनं कुर्वन्तः सन्ति। अत्र वर्गे प्रतिदिनं अभ्यासवर्गः भवति स्म। कक्षायां शिक्षकेण पाठितानां बिन्दूनां अभ्यासवर्गे अभ्यासः भवति स्म। तस्य अभ्यासवर्गस्य सम्पूर्णं दायित्वम् एतेषां स्वयं सेवकानाम् आसीत्। तत्र पूर्वमेव बहु चिन्तनं कृत्वा सिद्धतां कृत्वा चित्राणाम् उपयोगं कृत्वा बहु सुन्दरतया अभ्यासवर्गाः सञ्चालिताः। एवमेव इदानीमपि अस्मिन् कार्यक्रमेपि एते स्वयं सेवकाः सञ्चालनादिकार्यं कुर्वन्तः सन्ति। एतेभ्यः स्वयं सेवकेभ्यः अहं भूमापक्षतः हार्दं धन्यवादं समर्पयामि। एवमेव सर्वेपि प्रतिभागिनः तत्र देशस्य नानाकोणेभ्यः विदेशेभ्यः अपि प्रतिभागिनः सन्ति। ते सर्वेपि अत्यन्तम् उत्साहेन अत्र भागग्रहणं कृतवन्तः। अस्मिन् समारोपकार्यक्रमेपि बहवः अत्यन्तं सुन्दरतया प्रतिभाप्रदर्शनं कृतवन्तः। अग्रेपि वयं भूमापक्षतः एतादृशकार्यक्रमाणाम् आयोजनं करिष्यामः। तत्रापि भवतां सर्वेषाम् एवमेव सहयोगः भवति इति मम विश्वासः। अतः सर्वेषां प्रतिभागिनां कृतेपि अहं सन्दर्भेऽस्मिन् धन्यवादं समर्पयामि। एवमेव सम्प्रति फेस्बुक् मध्ये बहवः अमुं कार्यक्रमं पश्यन्तः सन्ति, तेभ्यः सर्वेभ्यः अपि अहं धन्यवादं समर्पयामि। अस्याः भूमासंस्थायाः संस्थापकः वर्तते डाक्टर् विश्वनाथ हेगडे महोदयः। यथा आत्मानं विना शरीरे कापि चेष्टा न भवति, तथा भूमायाः आत्मा वर्तते विश्वनाथ हेगडे महोदयः। अयम् अहर्निशम् एतत् कार्यं कुर्वन् अन्यान् प्रेरयन् अन्येभ्यः कार्यं कुर्वन् कारयन् अन्येभ्यः कार्यं कारयन् संस्थायाः समुन्नतिं साधयन् वर्तते। अतः विश्वनाथ हेगडे महोदयस्य पक्षतः मम पक्षतश्च पुनरेकवारं सर्वेभ्यः धन्यवादान् वितीर्य अहं विरमामि। जयतु संस्कृतं, जयतु भारतं। नमस्काराः, पुनर्मिलामः। डाक्टर् श्रीकर जी एन् महोदयाय धन्यवादाः। अधुना मुख्य अतिथिमहोदयस्य अनुमतिं स्वीकृत्य कार्यक्रमोऽयम् अत्रैव शान्तिमन्त्रेण परिसमाप्यते। अहं वदामि, सर्वे शृण्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखवाग्भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादाः। जयतु संस्कृतं, जयतु भारतम्। क्षम्यतां क्षम्यतां क्षम्यताम्। मम नाम दीपक सोमयाजी। रवीश महोदय, लाइव शॉप कर्तुं शक्नोति? वदन्तु। सर्वे पंचगणा भागिनः अहं निवेदयामि।